गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धः अथ षष्ठोऽध्यायः। राजोवाच न नूनं भगवात्मा रामाणां योगसमीरित ज्ञानाववर्जित कर्मबीजानाम् ऐश्वर्याणि पुनः क्लेशधानि भवितुमर्हन्ति यदृच्छयोपगतानि। ऋषिरुवाच सत्यमुक्तं किन्त्विह वायेके न मनसोद्धा विश्रम्भम् अनवस्थानस्य षटकिरात इव सङ्गच्छन्ते। तथा चोक्तं न कुर्यात् तर्हि चित्सख्यं मनसि ह्यनवस्थिते यद्विश्रम्भात् चिराच्छीर्णं च स्कन्द तप ऐश्वरं नित्यं दधाति कामस्य छिद्रं तमनुयेरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुंश्चली। कामो मन्युर्मदो लोभः शोकमोहभयादयः कर्मबन्धश्च यन्मूलः स्वीकुर्यात् को नु तद्बुधः। अतैवम् अखिललोकपालललामोऽपि विलक्षणैः जडवद् अवधूतवेषभाषा चरितैः अविलक्षित भगवद् प्रभावो योगिनां साम्पराय विधिम् अनुशिक्षयन् स्वकलेवरं जिहासुः आत्मन्यात्मानम् असंयवहितम् अनर्थान्तरभावेनान्वीक्षमाणः उपरतानुवृत्तिरुपरराम। तस्य वा एवं मुक्तलिङ्गस्य भगवत ऋषभस्य योगमायावासनया देह इमां जगतीम् अभिमानाभासेन सङ्क्रममाणः कोङ्कवेङ्ककुटकान् दक्षिणकर्णाटकान् देशान् यदृच्छयोपगतः कुटकाचलोपवने आस्य कृताश्मकवलः उन्माद इव मुक्तमूर्धजो असंवीत एव विचचार। अत समीरवेगविधूत वेणुविकर्षण जातोग्रधावानलः तद्वनमालेलिहानः सहतेन ददाह। यस्य किलानुचरितम् उपाकर्ण्य कोङ्कवेङ्ककुटकानां राज्यार्हन्नामोपशिक्ष्य कलावधर्म उत्कृष्यमाने भवितव्येन विमोहितः स्वधर्मपथम् आकुतो भयम् अपहाय कुपतपाखण्डम् असमञ्जसं निजमनीषया मन्तः सम्प्रवर्तयिष्यते। येन वावकलो मनुजापसदा देवमाया मोहिताः स्वविधिनियोगशौचचारित्रविहीना देवहेलनान्यपव्रतानि निज निजेच्छया गृह्णानाः अस्नानानाचमनाशौच केशोल्लुञ्चनाधीनि कलिना धर्म बहुलेनोपगतधियो ब्रह्म ब्राह्मण यज्ञपुरुष लोकविदूषकाः प्रायेण भविष्यन्ति। ते च ह्यर्वाक्तनया निजलोकयात्रयान्तःपरम्परया आश्वस्ताः तमस्यन्ते स्वयं एव प्रपतिष्यन्ति। अयम् अवतारो रजसोपप्लुत कैवल्योपशिक्षणार्थः।
तस्यानुगुणान् श्लोकान् गायन्ति अहो भुवः सप्तसमुद्रवत्या द्वीपेषु वर्षेष्वधिपुण्यम् एतत् गायन्ति यत्र जना मुरारेः कर्माणि भद्राण्यवतारवन्ति अहो नु वंशो यशसावधातः प्रयव्रतो यत्र पुमान् पुराणः कृतावतारः पुरुषः साध्यः चचार धर्मं यथा कर्म हेतुं कोन्वस्य काष्ठामपरो अनुगच्छेत् मनोरथेनाभ्यभवस्य योगी यो योगमायाः स्पृहयत्युदस्ता यसत्तया येन कृतप्रयत्नाः इति स्म सकलवेदलोकदेवब्राह्मणगवां परमगुरोः भगवत ऋषभाग्यस्य विशुद्धाचरितं ईरितं पुंसां समस्तदुश्चरिताभिहरणं परममहामङ्गलायनम् इदमनुश्रद्धयोपचितया अनुशृणोध्याश्रावयति भावहितो भगवति तस्मिन् वासुदेव एकान्ततो भक्तिरनयोरपि समनुवर्तते यस्यां एव कवय आत्मानम् अविरतं विविधवृजिन संसारपरितापोपतप्यमानम् अनुसवनं स्नापयन्तः तयैव परया निर्वृत्या ह्यपवर्गम् आत्यन्तिकं परमपुरुषार्थमपि स्वयमासाधितं नो ये वाध्रियन्ते भगवती यत्त्वेनैव परिसमाप्तसर्वार्थाः राजन्पतिर्गुरुरलं भवतां यधूनां दैवं प्रियः कुलपतिः क्व च किङ्करो वः अस्त्वेवमङ्ग भगवान् भजतां मुकुन्दो मुक्तिं दधाति तर्हि चित्स्म न भक्तियोगम् नित्यानुभूतनिजलाभनिवृत्ततृष्णः श्रेयस्य धद्रचनया चिरसुप्तबुद्धेः लोकस्य यः करुणया भयमात्मलोकम् आख्यान्नमो भगवते ऋषभाय तस्मै इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ऋषभदेवानुचरिते षष्ठोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।